श्रीगणेशाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। अस्य श्रीविश्वावसु नाम संवत्सरस्य दक्षिणायणे हेमन्तऋतो मार्गशीर्षमासे शुक्लपक्षे अद्य द्वादशान्तसौ वासराद्वासरस्तौ भौमवासरयुक्तायाम् अद्यदिवसनक्षत्रे अश्विनीनक्षत्रे महानक्षत्रे अनुराधानक्षत्रे वृश्चिकस्थिते श्रीसूर्ये मेषस्थिते चन्द्रे कर्कस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृह्यत यथा यथा स्थानानि तत्सु वर्याणयोगे बालवकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्वर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणं कार्यसिद्धिं च पञ्चाङ्गफलमत्वम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरि ओम्।